मदनुग्रहाय परमं गुह्यमध्यात्मसंहितां यद्वयोपचसेनाहोऽयं विदितो मम भवाप्यो हि भूतानां श्रुतो विस्तरशो मया ततः कल्पतरामाज्ञामपि चाव्ययम् एवमेतद्यथार्थ परमात्मानं परमेश्वर दृष्टुमिच्छामि ते रूपैश्वरं पुरुषोत्तमम् अन्यसे यदि तच्छक्यं मया दृष्टमिति योगेश्वर ततो मे त्वं दर्शयामानमव्ययम् श्रीभगवानुवाच पश्य मे पाठरूपाणि शतशोधसहस्रश नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्याङ्गसंरुद्धादश्विनौ मरुतस्तथा बहुनिर्दिष्टपूर्वाणि पश्याश्चर्याणि भारत इमैकस्य जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे प्रागेश यच्छाम्यं द्रष्टुमिच्छसि न तु मां शक्यते द्रष्टुं वरेणैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सत्यवाच एवमुक्त्वा तदोरयन्मार्योगेश्वरो हरिः दर्शयामास पार्थाय परमरूपमैश्वरम् अनेकवक्त्रनयनमनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोदरायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवमनघं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेदुग्रपदुत्थिता यदि भासदृशि सा स्यात् भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृत्स्नं भवेद्वर्त्मामनेकधा अपश्यत देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टो हृष्टरोमादनञ्जयः प्रणम्यसे सारेवं कृताञ्जलिराशतम् अर्जुनवाच पश्यामि देवास्तव देवदेव सर्वान् तथागोतविशेष सन्धान् ब्रह्माणमीश कमलासनस्य विशेष सर्वान् दुर्गाश्च देव्यान् अनेकभागोदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् पश्यामि विश्वेश्वरक्रियेश्वरूपम् कीर्तिनं गदिनं च कृणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि पाण्डवनीचं सान्ता चिन्तामणलागयतिमाप्रमेया माक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययशाश्वतधर्मगोप्ता सनातनस्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि कान्तिर्मुदासवक्त्रां स्वकीर्तिसारे स्वमितं प्रपन्नम् त्वावामिनिव्योरिदमन्तराणि व्याप्तां त्वयैकेन निशच्च सर्वा दृष्ट्वा दूतं लोकमोग्रं तवेदां लोकत्रयं प्रकटितं महात्मन् अनिहितां सुरसङ्घा विशन्ति केचित् भीताः प्राञ्जलयो गृह्णन्ति स्वस्ति कृपा ब्रह्मचेतसङ्घा सुवन्ति वास्तु दिविपुष्कराणि रुद्रादित्या वसवो ये च साध्या विश्वेश्विनो मरुतश्चोष्टभाष गन्धर्वयक्षासुरसेतसङ्घा विंशन्ति त्वां विस्मिताश्चैर्यसर्वे रूपामात्रे बहुवाक्यनेत्रं
महाबाहो बहुबाहु कृपालं बहुदं बहुदं सागरानं विश्वालोका प्रगतिकास्तथाः नमः शक्ति कमने कवर्णां व्यातं नमः कविशारनेत्रं विश्वाहिका प्रगतिकान्तरात्मा विघ्नेन वृन्दानि च च विष्णु दष्टा